श्री गुरुभ्यो नमः। नमस्काराः सर्वेभ्यो आचार्येभ्यो गुरुभ्यो। भास्करनामनामधेयोऽहम् इदजिल्लायां जड्पीएचएस कोत्तकोप्पेर्ला इति नाम पाठशालायां गत 18 वर्षेभ्यः अहम् उपाध्यायरूपेण कार्यं कुर्वन् अस्मि। तत्र कारणमस्ति मम उपाध्यायवृत्तिः अत्यन्त प्रीतिपात्रः। आयातपि बहवः आचार्याः विभिन्न शैक्षिकाः मम उपाध्यायवृत्तिं प्रेरितवन्तः। तान् सर्वान् गुरून् संस्मरन् तेषां वन्दनमन्दारान् समर्प्य विधाय इदानीमहं बोधनीयविषये कालांशे मम ऐच्छिकविषयः अस्ति साहित्यशास्त्रम् आधुनिकमनोवैज्ञानिकशास्त्रे एवं कृत्रिममेधा इत्यादि शास्त्रेषु तस्य योगदानम् एवं परिशोधनविषयाः के इति अत्र मम दृष्ट्या कथं भारतीयसाहित्यशास्त्रग्रन्थान् उपयोगं भवति, तेषां योगदानं कथं वयम् आधुनिक विद्यार्थीनां समन्वयपूर्वकरूपेण कथं पाठनीयम् इति मे मनसि किञ्चित् स्थालीपुलाकन्यायेन वक्तुं शक्नोमि। सरामः साहित्यं सहितस्य भावं साहित्यम् इति कथ्यते। हितं नाम किं? किमर्थं हितम् अस्माकं कृते आवश्यकं भवति इति प्रश्नां पृच्छामः। तत्र हितं नाम सर्वमानवादीनां सर्वसमाजस्य यत् हितं बोधयति, यत् शुभं ददाति, अत्यन्त शान्तिपूर्वक समाजनिर्माणार्थं कः वस्तुः बोधयति तदेव हितम् इति। मनुष्याणां मानसिकस्थितिः सैकलाजिकल स्टेटस एवं तेषां चिन्तनीयविषयाः अत्यन्त मृदुस्वरूपाः। सर्वदा विपरीत बुद्धयः जायन्ते परिसरानुसारम् इति यदि वयं पश्यामः, तस्य मनसि यदि वयं हितवचनानि अथवा यदि वयं न श्रावयामः, तेषु मानवीय करुणा शान्तिः एतादृश अत्यावश्यकगुणाः मृग्यं भविष्यति, तत्र नात्र संशयः। अतः सर्वमानवादीनां साहित्यं तेषां सर्वशान्ति स्थापनार्थं समाजे साहित्यशास्त्रम् अत्यन्त आवश्यकमिति निर्बन्धरूपेण वक्तुं शक्नोमि। वाल्मीकिमहर्षिणा विरचितं रामायणं न केवलं भारतीयानां कृते गर्वकारः, परन्तु सर्वमानवादीनां विश्वे ये मानवाः सन्ति तेषां सर्वेषां कृते अत्यन्त आदरणीयग्रन्थः, आचरणीयग्रन्थः श्रीमद् रामायणं। तत्र तस्य प्रारम्भः अपि यदि वयं परिशीलयामः, श्रीवाल्मीकिमहर्षिः प्रथमं क्रौञ्चद्वन्द्ववियोगेन यत् श्लोकम् आगच्छति, शोकं श्लोकत्वरूपेण विपरिणामं जातं। तत् मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत् क्रौञ्चमिथुनाद्येकम् अवधीः काममोहितम् इति साक्षात् वाल्मीकिमहर्षिः क्रौञ्चवियोगेन यत् शोकं सञ्जातं, तत्र तस्य श्लोकमेव शोकत्वरूपेण बहिः आगतः। अतः ध्वन्यालोकम् इति अलङ्कारशास्त्रग्रन्थे यत् उत्कृष्टशास्त्रमस्ति, तस्मिन् सहृदय हृदय
आनन्दवर्धनः आनन्दवर्धनो नाम अलङ्कारिकः रामायणं यदा जातं तदेव श्लोकः शोकः श्लोकत्वमागतः इति विचारणासमये वैज्ञानिकस्य मनोवैज्ञानिकविषयात् तत्र साहित्यसम्बन्धं यदि परिशीलयामः परिष्कारः अर्थात इमोशनल कैथसिस एवं आर्ट थियरी यदस्ति वैज्ञानिकाः यद्विषयं निरूपितवन्तः आर्ट थियरी अर्थात तत्र मानवस्य ये क्लेशः अथवा बहवः अनुभूतयः उद्बोधयन्ति प्रसारयन्ति प्रज्वलन्ति तत्र आर्ट माध्यमेन कला माध्यमेन तेषां भावावेशान् परिष्कृत्य तेषां हृदय नैर्मल्यं निर्माल्यं शान्ति स्थापनं भविष्यति इति ते निरूपितवन्तः। अर्थात् विना साहित्यं समाजे शान्तिः वा करुणादि गुणान् वा तत्र प्रतिष्ठापनं कर्तुं न शक्नुमः इति वयं एतादृश परिशीलनात्मकమైన रूपेण पश्यामः चेत् जानीमः एव इति नाम अत्यद्भुत रमणीय सिद्धान्तं यदि वयं परिशीलयामः चेत् तत्र ध्वनिसिद्धान्तः नैयायिक एवं मनोवैज्ञानिकादिविषय समन्वय रूपेण तत् शास्त्रं यदि वयं विचारणं कर्तुं शक्नुमः इति ग्रन्थे अभिधा लक्षण व्यञ्जन एवं तान् व्यापारान् एतादृश वचनस्य शब्दस्य शक्त्यर्थं यद् विचारणा अस्ति तस्मिन् विचारे अत्यन्त परिशोधनीय अंशाः जनयन्ति एव। विशेषतः ध्वनिः यदस्ति तत्र चमत्कार विशेष रूपः प्रतीयमानार्थः इति यत् कथितमस्ति तस्मिन् विषये यदि वयं पश्यामः तत्र ध्वनिः इति यत् चमत्कार वस्तुः अस्ति न तत् केवलं सूचनामात्रकः न केवलं सूचनावाहकः अपितु तत्र अत्यंत संवेदनीयाः इति जानीयाः। तत्र ध्वनिविषये that's not only data carrier but also it is a deep reconcile. एवं ध्वन्यालोके आनन्दवर्धनः प्रतीयमानार्थस्य विशेषम् एवं कथयति। अस्मिन् तारिकायां प्रतीयमानं पुनरन्यदेव वस्वस्तु वाणीषु महाकवीनां यत्तत् प्रसिद्ध अवयवातिरिक्तं विभाति लावण्य विभाङ्गनासु। इत्यत्र यदि वयं विचारं कुर्मः अवयवेभ्यः पृथक् विभाति परन्तु अत्र संपूर्ण रूपतया विभिन्न अत्यंत रमणीयत्वं यदि वयं पूर्णतया पश्यामः चेत् तत् विभिन्नः एवं रमणीयः भवति इति। तत्र एव एतद् विषयं यदि वयं वैज्ञानिकरूपेण परिशीलयामः समन्वयं करोति चेत् कॉग्निटिव साइंस एवं गेस्चरल प्रिंसिपल एंड होल मेथडोलॉजी होल थियरी एतदपि मनोवैज्ञानिकविषये सम्यक् रूपेण आधुनिक वैज्ञानिकाः निरूपितवन्तः। परन्तु एकादश शताब्दात् पूर्वमेव ध्वन्यालोककारः एतद्विषयं रमणीयरूपकेण उक्तवन्तः। एवं ध्वन्यालोकस्य योगदानम् आधुनिक अत्याधुनिक वैज्ञानिक विषयः अस्ति यत् कृत्रिममेधा। एतस्मिन् विषये अपि ध्वन्यालोक सिद्धान्तः अत्र अत्यन्त उपयोगकरं भवति। यथा हि तत्र व्यक्तिः आदेशं ददाति कृत्रिममेधार्थं
तत् कृत्रिममेधा अविधार्थं जानाति परन्तु तत्र व्यङ्ग्यार्थं न जानाति। वर्धनस्य विवक्षा सिद्धान्तं यदस्ति अर्थात् कांटेक्स्ट इनिशिएंट एवं संदर्भानुसारम् अर्थनिर्णयः यदस्ति अर्थात् स्कैर्जम डिटेंशन इति यत् उच्यते एतान् सर्वान् अंशान् स्वीकृत्य यदि वयं छात्रेभ्यः सम्यक् शोधनापूर्वकरूपेण अन्वयरूपपूर्वकेन परिशोधनात्मकपूर्वकेन यदि वयं ध्वन्यालोकं वा काव्यप्रकाशं वा एवं विधः यदि वयं संस्कृतसाहित्यशास्त्रं बोधयिष्यामः अत्यन्त उपयोगकरं भवति आधुनिकछात्रेभ्यः। अतः वयं संस्कृतसाहित्यशास्त्रं विश्वविद्यालये एवं बोधनीयमिति मे मतिः। ईदृश अवकाशः भवान् दत्तवन्तः तदर्थम् अहं धन्यवादान् समर्पयामि। धन्यवादाः, नमस्काराः।